श्रीगुरुभ्यो नमः। हरिः ओम्। विघ्नेश्वरो विघ्नविदूरकारी निर्विघ्नकार्येषु फलं सुसिद्धम्। विघ्नेश्वरो नाम सुरेषु पूज्यो वधूवराभ्यां वरदा भवन्तु। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दरकोमलाङ्गी भूगर्भजाता भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। शिवस्य पत्नी गिरिराजपुत्री सुवर्णदिव्याम्बररत्नभूषा कल्याणगौरी शुभमङ्गलार्थी वधूवराभ्यां वरदा भवन्तु। जानक्याः कमलामलाञ्जलिपुटे याः पद्मरागायताः न्यस्ता राघवमस्तके च विलसत्कुन्दप्रसूनायताः स्रस्ताश्यामलकायकान्तिकलिता या इन्द्रनीलायताः मुक्तास्ताः शुभदा भवन्तु भवतां श्रीरामवैवाहिकाः। श्रीभद्राचलदिव्यभव्यशिखरः प्रोत्तुङ्गसौधान्तरे नित्यश्रीमतिसुन्दरे मणिमये सिंहासने भासुरे स्वासीनः सह सीतया मुदितया वामाङ्कविश्रान्तया श्रीरामः परिपूर्णशाश्वतसुखौ कुर्यादिमौ दम्पती। राजन्तौ रजपञ्चबाणसदृशौ राकेन्दुबिम्बाननौ रम्यभ्रूयुगलौ रथोत्सवयुतौ रम्भादिनाट्यप्रियौ रत्नां चन्द्रमणीयकङ्कणधरौ राजाधिराजार्चितौ